अमृतेः अमृतं ब्रह्मणि सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि मे श्रोत्रेः स्थिताः श्रोत्रं हृदये। केभ्यः धाभे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा भोवो येषां किञ्चनामवत् या ते रुद्रशिवा धनो शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसेः इमागुं रुद्राय तवसे कवर्धिनेः षड्धीराय प्रभरामरेधं विरूपाक्षं विश्वरूपाय वै नमो नमः। तस्मै।